कवीनामो श्रोस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदा आनशृण्वन्नोतिभिस्सेदसादनं श्रीमहागणाधिपतये प्रणो देवे सरस्वती वाजेभिर्वाजनेवते धीनाम वित्रयोतो श्रीमहासरस्वत्यै नमः। गुरुब्रह्मा गुरुर्विष्णुः गुरुदेवो महेश्वरः गुरुस्साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। श्रीगुरुभ्यो नमः। हरिः ओं। देवीं वाचमन्द्रयन्त देवास्तां स्वरूपा पशुभवदन्ते सानो मन्त्रेषु मूर्तिन्दुहाना धेनुर्वागस्मानवशिष्टदयितो अयं मुहूर्तः सुमुहूर्तोऽस्तु। मुहूर्तकाले सूर्यादीनां ग्रहाणाम् अत्यन्त अनुकूल्यता फलसिद्धिरस्तु। आचम्य गोविन्दानं दामोदरां संकर्षेण वाद्यवनर्जुनाम् उद्धानं पुरुषोत्तमानं मधोक्षाय नमः। नारसिंहानं अच्युतानं उपेन्द्राय नमः। श्रीकृष्णाय नमः। श्रीश्वरब्रह्मणे नमः। उत्तिष्ठन्तो भूतविशाजायिते भूं भारगैते शामरोधेन ब्रह्मकर्मसमारभे। ओमापूज्योतिरसमुतं ब्रह्मभूर्भवस्रो उभाभ्यां जपे शोभने मुहूर्ते महाविश्वराज्ञवर्तमानस्याद्य ब्रह्मणः तिथि प्रार्थे श्वेतपराहकल्पे वैवस्वन्दरैकलयुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखण्डे मेरोह दक्षिणदिग्भागे श्रीशैलस्य वायुप्रदेशे कृष्णा गोदावरीप्रदेशे समस्तयोता गोब्राह्मणः हरिहर गुरुसिंहसन्निधोऽस्मिन् वर्तमानं व्यावहारिक चान्द्रमाण क्रोधनाम संवत्सरे उत्तरायणे शशिऋतौ फाल्गुणमासे शुक्लपक्षे अद्य द्वादश्यां वासरः वासस्थो शुभवासरे शुभनक्षत्रे शुभयोगे शुभकर्णे वङ्गनुषे निष्ठायां शुभतिथौ यजमानस्य गोत्रोद्भवस्य कौन्निषगोत्रोद्भवस्य नारायणचक्रवर्तिनामधेयस्य धर्मपत्नी ललितानामधेयस्य नक्षत्रयाधिपत्या पुष्यमे नक्षत्रे सायकृनामधेयस्य रोहिणक्षत्रे विदुर्गानामधेयत्या स्वातिनक्षत्रे नागश्रीविद्यानाम्न्या विशाखनक्षत्रे सायजरन्नामधेयस्य भरद्वाजगोत्रस्य शिवराङ्गट्टिचित्तानक्षत्रस्य आदिलक्ष्मी कामेश्वरी श्वेतानामधेयत्या मादिट्लगोत्रोद्भवस्य अनिलरेड्डी अर्चनानामधेयत्या श्रीजानाम्न्या गौरीनाम्न्या राहुलनामधेयस्य वसुनीलगोत्रोद्भवस्य राजरेड्डिनामधेयस्य सरितानामधेयत्या धीरजनामधेयस्य भरद्वाजगोत्रस्य पवनकुमारनामधेयस्य हरदेशगोत्रस्य विष्णुजयशङ्करनामस्य गिरिजानामधेयत्या वेङ्कटविश्वेशनामधेयस्य श्री अपर्णा शिवशङ्करनामस्य विद्यारण्यभारुनायकनामधेयस्य शिरीषानाम्न्या मेधस्विनाम्न्या मोतिकानाम्न्या कौण्डिषगोत्रस्य कनशास्त्रीनामधेयस्य सूर्यमहालक्ष्मीनामधेयत्या श्रीवत्सगोत्रस्य वेङ्कटरविकरनामस्य सूरशैलजानामधेयत्या अन्नपूर्णा श्रीदत्तानाम्न्या भुवनेश्वरनाम्न्या रविसाई षण्मुखानामधेयस्य काश्यपसगोत्रस्य विजयरामकृष्णनामधेयस्य उषाराणामधेयत्या साईनामधेयस्य सुदर्शन काश्यपनामधेयस्य विद्यानाम्न्या श्रीनिकानाम्न्या भरद्वाजगोत्रस्य वेङ्कटरमणस्य संस्कृतानामधेयत्या सिद्धान्तो स्वामिनामधेयस्य भरद्वाजनामधेयस्य कौण्डिषगोत्रस्य सुधाकरनामधेयस्य प्रियङ्कनामधेयत्या भवज्ञानामधेयत्या विनुकुलगोत्रस्य वरेन्द्रनामस्य पद्मावतिनामधेयत्या प्रतिभानाम्न्या चट्टागोत्रस्य सन्तोषकुमारस्य भावनानामधेयत्या सुभिक्षगोत्रस्य रामचन्द्रनामधेयस्य गीतानामधेयत्या प्रवीणकुमारस्य सुवितानामधेयत्या कार्तिकेयनामधेयस्य कल्याणरावनामधेयस्य बोडागोत्रस्य गोवर्धनामस्य चन्द्रानामधेयत्या शान्वीनाम्न्या साम्यसायनामधेयस्य सञ्जयनामस्य वृषट्लगोत्रस्य वीरनामधेयस्य वारीनामधेयत्या श्रीवर्धनामस्य विभानाम्न्या कौण्यगोत्रस्य महेन्द्रगौडनामस्य बिन्दुशिवांशुगौडनामधेयस्य महातेजस्वीनाम्न्या सुशीलनामधेयस्य रमादिगोत्रस्य लक्ष्मीहनुमन्तनामधेयस्य चरणतेजनामधेयस्य श्रीट्लगोत्रस्य रमेशनामधेयस्य श्रीवान्नामधेयत्या विशालाक्षनाम्न्या भव्यानाम्न्या शौनकसगोत्रस्य सुब्रह्मण्यकरुणानामधेयत्या हरिप्रज्वलनामस्य सञ्जय श्रीपादनामधेयस्य सुमूलगोत्रस्य श्रीनिवासराजनामस्य श्रीनामधेयत्या काशीगोत्रस्य विष्णुमूर्तिनामधेयस्य नागुरनामधेयत्या नागरतानाम्न्या शिवकुमारनामस्य श्रावणीनाम्न्या दीपिकानाम्न्या रामाञ्जलगोत्रस्य वेङ्कट अच्युतानामस्य सीतानामधेयत्या अर्शिकानामधेयत्या अर्शिकानाम्न्या अर्जुननामधेयस्य पीडिपालगोत्रस्य सतीशरेड्डिनामस्य काव्यानामधेयत्या अभृगृणामधेयस्य अद्विग्रेड्नामस्य श्रीधरनामस्य राजेश्वरनाम्न्या शाणुकुशगोत्रस्य सुब्रह्मण्यामस्य करुणानामधेयत्या हरिप्रज्वलनामस्य सञ्जयनामस्य श्रीपादनामधेयस्य पार्थूलसगोत्रस्य रविरामकृष्णामधेयस्य रमादेवनामस्य साईकौशिकनामधेयस्य साईकीर्तनानाम्न्या अविधसगोत्रस्य पणिभूषणनामधेयस्य कृष्णवेनामधेयत्या नीलोहितानामधेयस्य कैलाशकवर्धनामधेयस्य भरद्वाजगोत्रस्य रेणुकाबाईनामधेयस्य आनन्दसिंहनामधेयस्य निहारिकानाम्न्या परमितनामधेयस्य वैभवनामस्य सुरेन्द्रनामधेयस्य हनोसिंहनामधेयस्य श्रीवत्सगोत्रस्य यशाङ्गनामधेयस्य कोनलगोत्रस्य प्रकाशनामधेयस्य गणेशलगोत्रस्य वेङ्कटेश्वरनामधेयस्य श्रीदेवीनामधेयत्या मनीषकुमारनामस्य जतीशशेट्टिनामधेयस्य मुद्रेड्लगोत्रस्य नरसिंहरेड्डिनामस्य सूर्यकलनामधेयत्या कोण्डलरेड्डिनामस्य शिवगोत्रस्य साईबाबनामधेयस्य साईरावनामधेयत्या श्रीनिगोत्रस्य रमेशायनामस्य रविकान्तनामधेयस्य वेङ्कटदेवांशनामधेयस्य चेक्षितानामधेयत्या रसकुलगोत्रस्य शरत्कुमारनामस्य रमादेवनामस्य कौशेषगोत्रस्य नागेन्द्रशरणनामधेयस्य दीपिकानामधेयत्या नोक्षनाम्न्या
अनमोलनामधेयस्य मणिनामधेयस्य देशनामधेयस्य चवनवंशगोत्रस्य रविकुमारनामधेयस्य शिरीषानामधेयस्य प्रमीलनामधेयस्य रामाञ्जलगोत्रस्य वेङ्कटाचलनामधेयस्य सीतानामधेयस्य हर्षिकानामधेयस्य अर्जुननामधेयस्य भारमशगोत्रस्य रमेशनामधेयस्य ज्योतिनामधेयस्य वेङ्कटेशनामधेयस्य झान्सीनामधेयस्य अद्वैतनामधेयस्य पैडिपालगोत्रस्य सतीशरेड्डिनामधेयस्य काव्यरेड्डिनामधेयस्य अभिरेड्डिनामधेयस्य अद्विकरेड्डिनामधेयस्य पद्मगोत्रस्य कृष्णारावणस्य रैतानामधेयस्य विनयकुमारेड्डिनामधेयस्य विनयकुमारेड्डिनामधेयस्य नूलङ्गुलगोत्रस्य श्रीनिवासनामधेयस्य शेषम्मनामधेयस्य वेङ्कटदेवांशस्य कौशिकगोत्रस्य रामरावनामधेयस्य सरस्वतीनामधेयस्य पाणपालगोत्रस्य ललिताप्रसादनामधेयस्य गोविन्दकुमारनामधेयस्य कृष्णेन्द्रनामधेयस्य बिन्दुमाधवस्य अद्वैतनामधेयस्य विष्णुवर्धनरावणस्य प्रत्यूषनाम्न्या असितानाम्न्या महतीनाम्न्या सीतानस्य काश्यपगोत्रस्य शारदानस्य वेङ्कटनारायणराजनामस्य सोनियाराजनामस्य वेद आदित्यनामधेयस्य नित्यानाम्न्या कौमुदलगोत्रस्य शिवप्रसादनामस्य नागरत्ननामधेयस्य प्रह्लादनामस्य कौंडिशगोत्रस्य रविनामस्य सुनीतानामधेयस्य भव्यतेजनामधेयस्य शाण्डिलिशगोत्रस्य रामप्रसादनामस्य मन्दिरानामधेयस्य लक्ष्मीनरसिंहमूर्तिनामधेयस्य काश्यपगोत्रस्य कृष्णराघवेन्द्रनामस्य शिरीषानामधेयस्य आनन्दनामस्य कोलुलगोत्रस्य भास्करनामस्य ज्येष्ठानामधेयस्य दर्शिकानामधेयस्य मूलकुलगोत्रस्य मल्लिकार्जुनामधेयस्य राजकलनामधेयस्य दीपिकानाम्न्या पश्चिमगोत्रस्य श्रीनिवासनामस्य आर्द्रानक्षत्रस्य मानसानामस्य मखानक्षत्रस्य भुविकनामधेयस्य पूर्वाषानक्षत्रस्य भार्गवसुगोत्रस्य सरोजनामस्य चैत्रकृष्णामधेयस्य रजनीकृष्णामधेयस्य प्रियांकानाम्न्या मैथिलीनाम्न्या मीनाक्षनामस्य तेजस्वीनामधेयस्य भरद्वाजगोत्रस्य चन्द्रमनामधेयस्य श्रीवानामस्य मल्लिकानाम्न्या साई विश्वनाथनामस्य दावलीनामस्य निभिरानामस्य सायचरणनामस्य मोहननामधेयस्य तावुपासापालगोत्रस्य सती विश्वेश्वरनामधेयस्य वसुधानामधेयस्य रमकृष्णनामधेयस्य पैडिपालगोत्रस्य रमेशनामस्य चित्तानक्षत्रस्य नागमणि अनुराधानस्य रेवन्तनामधेयस्य स्वातिनक्षत्रस्य सुप्रतीक अश्विननक्षत्रस्य पैडिपालगोत्रस्य सुन्दरेड्डिनामस्य पद्मनामधेयस्य दिलीपरेड्डिनामस्य निकितानाम्न्या नीरवनामधेयस्य काश्यपगोत्रस्य कृष्णानन्दनामस्य वेङ्कटनागलक्ष्मणामधेयस्य वेङ्कटनामस्कनिखिलनामधेयस्य यालकुलगोत्रस्य सुमरेड्डिनामस्य लावण्यनामधेयस्य अभिषेकनामस्य कार्तिकेयनामस्य शिशिकानाम्न्या सतिरेड्डिनामस्य अण्डमनाम्न्या श्रीवत्सगोत्रस्य सुरेन्द्रनामधेयस्य पद्मजानामधेयस्य सदृशगोत्रस्य वेङ्कटेशनामस्य चन्द्रकलानामधेयस्य राजेशनामधेयस्य सुरेशनामस्य राकेशनामधेयस्य विनोदगोत्रस्य वेङ्कटराजरेड्डिनामधेयस्य मार्कण्डेयगोत्रस्य सुधाकरनामधेयस्य चन्द्रकलानामधेयस्य कौण्डिन्यसगोत्रस्य वेङ्कटेशनामस्य सङ्गीतनामस्य कौंसगोत्रस्य सुन्दरनामस्य जीवनामस्य श्रीयांशनामस्य कार्तिकेयनामस्य जल्लेलगोत्रस्य रमेशनामस्य इन्द्रनामस्य तनुष्णामस्य विष्णुवर्धननामधेयस्य पैडिपालगोत्रस्य मुरलीनामधेयस्य स्वातिनामधेयस्य जाह्नवीनाम्न्या हयग्रीवनामधेयस्य पुलगोत्रस्य अङ्कमचौधरनामधेयस्य वेङ्कटशिरीषनामधेयस्य प्रज्ञासायश्रीधरनश्री नन्दीशनामधेयस्य पैडिपालगोत्रस्य अन्नपूर्णसाम्राजनामशिलगोत्रस्य शिवाजनामस्य मञ्जुषानामधेयस्य अर्जुननामधेयस्य ईशानाम्न्या भरद्वाजगोत्रस्य कमलानामस्य वेङ्कटमूर्तिनामधेयस्य रामचन्द्रमूर्तिनामधेयस्य शिरीषा कौण्डिशगोत्रस्य श्रीनिवासनामधेयस्य विजयभाग्यनामधेयस्य सहकुटुम्बानां गोत्रं सः वीरशट्लगोत्रोद्भवस्य सूर्यनारायणमूर्तिनामधेयस्य रमादेवनामधेयस्य वेङ्कटरत्नमणि सुष्मितानाम्न्या चन्द्रार्चितानामधेयस्य श्रीमणिशङ्करनामधेयस्य सहकुटुम्बानां गोत्रं कौण्यगोत्रस्य यादयनामधेयस्य सुवर्णनामधेयस्य वेङ्कटेशनामधेयस्य संगीतनामधेयस्य सहकुटुम्बानां क्षेमस्थैर्य धैर्यविजयाभयारोग्येश्वरावत्यर्थं धर्मार्थकामोक्ष चतुर्विद्याबलपुषासिद्ध्यर्थं चिन्तितमनोभीष्टफलसिद्ध्यर्थं राजद्वारे राजमुखे श्रोतासिद्ध्यर्थं जन्मनाशवशात् नामराशवशात् जन्मनक्षत्रवशात् नामनक्षत्रवशात् जन्मलग्नवशात् रावलग्नवशात् जन्माशवशात् नामाशवशात् महादशा अन्तर्दशा सूक्ष्मदशा प्राणदशा षड्बला वेदहजात्रिहृतो भद्रचक्रवशाच्च ये ये ग्रहाः अरिष्टस्थानेषु स्थिताः तैस्थे क्रियमाण करिष्यमाण वर्तमान वर्तिष्यमाण सूचित आगामि दुष्ट अरिष्टपरिहारद्वारा सततं शूलावाप्त्यर्थम् आदित्यादिनवग्रहदोषपीडापरिहारसिद्ध्यर्थम् आदित्यानवग्रहमध्ये विशेषतः शुभ एकादशस्थानफलावाप्त्यर्थं वीरनार्शिनि अर्धाष्टमशनि शनीश्वरग्रहदोषग्रहपीडपरिहारसिद्ध्यर्थं श्रीविद्याशक्तिपीठादित्यर्थं नित्यानन्दावत्यर्थं धनकनकवस्तुवाहनमित्यर्थं श्रीशारदाचन्द्रमणीश्वरस्वामिदेवता सम्पूर्णानुग्रहप्रसादित्यर्थं राजद्वारे राजमुखे सुतासिद्ध्यर्थं जगन्स्य सङ्कल्पितसकलकार्ययुतासिद्ध्यर्थं ब्राह्मणसहायन रुद्राभिषेचनपूर्वकध्यानवाहनादि षोडशोपचारपूजाञ्च करिष्ये ओं तदङ्गकलशाराधनञ्च करिष्ये कलशं गन्धादीनां भक्ष्याम् ओं पूजाद्रव्याणि देवं
आत्मानं च सम्प्रोक्ष्य ओं गणानान्वागमविवामहे कविं कवीनां श्रवस्तमं ज्येष्ठराजं ब्रह्मणस्पदानं शृण्वन्नोतिभिस्सेदसादनं प्रणम्य शिरसा देवं गौरीपुत्रविनायकं भक्त्या वासुदेवत्युमायुष्कामार्थसिद्धये महागणाधिपतये नमः। ध्यायामि ध्यानं समर्पयामि शान्तं पद्मासनस्थं शेषधनमुखं पञ्चवक्त्रनेत्रं शूलं भद्रं च खड्गं परशुमभिधं दक्षभागे हन्तं नागं पाशं च घण्टामृलिहुतं साङ्कुशं वामभागे नानालङ्कारयुक्तं स्फटिकमण्डिभं पार्वतीशं नमामि। वागर्धायव सम्पृक्तो वागर्धपरिवर्ते जगतः पितरौ वन्दे पार्वती परमेश्वरो श्री शारदाचन्द्रमो स्वामिने नमः। ध्यायामि ध्यानं समर्पयामि वाहयामि आसनं समर्पयामि नवरत्नसिंहासनं समर्पयामि पाद्यं समर्पयामि श्रीस्वर्घ्यं समर्पयामि मुखे आचमनीयं समर्पयामि योगस्थानभूजेडधातना महेरणाय चक्षुषे विशोधमनसः तस्य भयदेहनः सुधीर्यमादरः तस्मारङ्गमाव यस्य क्षजा च जन्मधा आपो जनेधातिनः पञ्चामृतस्नानम्। ओम आप्याजस्वेद क्षीरम ओम आप्याजस्व समेत देवक्षतस्त्वं भवावाजस्व संगधे क्षीरेण स्नपयामि ओम दधित्रावनो कार्षं कृष्णास्तस्य वाजनः सर्वे नमकार्त्रणायोगं सदाचितो क्रमसिद्धोदरसिदेजोस देवो वस्तुतोक्तमोपच्छिद्रेण पवित्रेण सौपूर्यस्तरस्नुभिः मधुवातारुदायते मधुक्षरन्दिशिन्दवः माध्येन सन्तोषधीमधुनक्तमदोषधिमधुमत्काधिमृजः मदद्योरक्षणपिता विद्यमानो वनस्पतिमधुमागुसुर्जः मा दीर्घावो भवन्तनः ओं सौदत्तवस्तुदिव्या जन्मने स्वादरेन्द्राय सहवीतनाम्ने स्वादरमित्राय वरुणाय वायवे बृहस्पतये मधुमाङ्गदाभ्यः झर्कयेन स्नपयामि। फलनीर्याफला पुष्पायाश्च पुष्पनेः बृहस्पति प्रसोदा तानो मुञ्छन्दकं हसः। ओं चण्डीश्वराय नमः। पूर्वतोत्तरनिर्माल्यं विसृज्य जो जातं प्रपद्यामित्यावाहं समर्पयामि समर्पयामि भवे भवेन पादयोः पाद्यं समर्पयाति भवे भवस्मर्घ्यं समर्पयामि भवध्वान्मुखे आचमनीं समर्पयामि वामदेवाय नमः। इति स्नानवंशस्य रुद्रस्य पृष्ठस्य अनुष्टुप्छन्दः अघोरजिः सङ्कर्षमूर्तिस्वरूपो योऽसावाइत्यः पुनरुद्रो देवता अड्डिचर्मायुष्टमुद्राभिषेकजपेन योगः सकलसिद्राध्यासिद्रो देवता एका गायत्री छन्दः द्वे जगत्यो परमे शुचिः श्री साम्ब सदाशिव प्रीत्यर्थे रुद्राभिषेकजपेन योगः सकलसिद्राध्यास्य श्रीरुद्रो देवता एका गायत्री छन्दः द्वे जगत्यो परमे श्री साम्ब सदाशिव रुद्राभिषेकजपेन योगः। सर्वकर्तात्मचेत्स्वं ब्रह्माण्डव्यादेह भजते मरुचा भासमानाभुजङ्गे कंठे कालाकवर्धा कलितेशशिखलाश्चण्डकोदण्डहस्ताद्रेक्षाद्राक्षभूषा प्रणतविहर शाम्भवा मूर्तिभेदा रुद्राश्री रुद्रसूक्तप्रतिभवान् प्रयच्छन्तु सौख्यम्। ओं शञ्च मे मयश्च मे प्रियञ्च मे कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वत्स्यश्च मे यशश्च मे भगश्च मे द्रविणञ्च मे यन्ताच मे धकाच मे क्षेमश्च मे दुरिश्च मे शुञ्च मे महश्च मे सम्मिश्च मे ज्ञात्रञ्च मे सुश्च मे प्रसुश्च मे शीलञ्च मे लयश्च मृतञ्च मे क्षञ्च मे नाम यच्च मे जीवादश्च मे दीर्घायुत्वञ्च मे मित्रञ्च मे भयञ्च मे सुगञ्च राय। ओं नमस्ते रुद्रमन्योतोषवे नमः। नमस्ते अस्तु धन्वणे बाहुभ्यां ते नमः। यादेशुश्रुतमाशुभं बभूव तेजनोः वासरव्या यादवदयानो द्रवणया यादिर्दशिवादनो घोरापापदाशने शयानस्तनुवासिन्दमयागरिशन्तावजाकुशय्यामुशङ्करिशन्तहस्ते भर्षस्तवे शिवाङ्गरे तदाङ्कुरमाहिकुं से पुरुषं जगद शिवे नमसात्वारिषाच्छावदामसे अथान सर्वमिज्जगदेक्षुं सुमनासतो अध्यवो तदधिवक्ता प्रथमो देव्याभिषेको हे कृष्णसर्वाञ्जम्भयन् सर्वाशयातु धान्यः असो व्यस्ताम्रोर्णतो भ्रस्तमङ्गलः ये क्षेमाकुरुद्राभितो दीक्षिता सहस्रो वै शाकं हेडयमहे सव्यावसर्पनीलग्रीवलोहितः उदयरङ्गोपादृषण्डदृषण्डद हर्यः उदयन विश्वाभूतनिष्ठमुदयादिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मेढुषय सत्त्वानुहन्तेभ्यो कर्णमः प्रमुञ्च धन्वनस्मभयोरात्रियोर्जां व्यासदेहः शिशवः परादाभगोपा अवदत्यधनस्तगुं सहस्राक्षिमेढुष्टमहस्ते बभूव तेथनोदयास्मान् विशदस्त्वक्षयावृभुजा नमस्ते अस्त्वायुधायानदाविष्णवे उभाभ्यां तिरुम बाहुभ्यां तव धन्वने परिते धन्वनो हेतरस्मारुणक्तु विशदः घोषधिस्तवारे संहितम्। ओं नमस्ते अस्तु विश्वेश्वराय महादेवाय त्र्यम्बकाय कालार्जुद्राय कंठाय मृत्युंजयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमो हिरण्यवाहवे सेनान्येभ्यो नमो नमो वृक्षेभ्यः अर्घ्येभ्यः पशूनामदये नमो नमः सस्तिंजासीते अथेनामदये नमो नामदये नमो नमो रोहिताय स्तपदये वृक्षानामदये नमो नमो मन्त्रणे वार्याय इक्षानामदये नमो नमो भवन्तये वारविस्कदायोषधीनां
पतये नमो नमः उच्चैर्घोषाय क्रन्दे देवतेनामृतये नमो नमः कृष्णवेदाय धावते हस्तनामृतये नमः नमः सह मानाजनि व्याधिनीनामृतये नमो नमः कुभाय शङ्करे स्तेनानामृतये नमो नमो शङ्कर ईश धीमते तिस्करानामृतये नमो नमः वञ्चते परिवञ्चते स्तायो नामृतये नमो नमो चैर्वे परिसराय अरण्यानामृतये नमो नमः सुरगाभिभ्यो जिघाकुंसभ्यं सदामृतये नमो नमो सिमभ्यो नक्तंजरभ्य प्रकुन्दानामृतये नमो नमः श्रीशने गिरिचराय कुलुञ्चानामृतये नमो नमः विषमभ्यो धन्वाभिभ्यश्च वो नमो नमः धन्वानेभ्य प्रधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो विषयेभ्यश्च वो नमो नमः स्यद्भ्यो विद्यद्भ्यश्च वो नमो नमः आसीनेभ्यस्यानेभ्यश्च वो नमो नमः स्वपद्भ्यो जागद्भ्यश्च वो नमो नमः तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभावदिभ्यश्च वो नमो नमः श्वेभ्यो अश्वपतिभ्यश्च वो नमः ओं नमः व्याधिनीभ्यो विविध्यन्तेभ्यश्च वो नमो नमः गणाभ्यः संपदीभ्यश्च वो नमो नमः गुत्सेभ्यो गुत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनानिभ्यश्च वो नमो नमः क्षत्रुभ्यः संग्रहेतृभ्यश्च वो नमो नमस्तक्षभ्यो अर्धकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्महरेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः शकुभ्यो धन्वकुभ्यश्च वो नमो नमो मृगेभ्यश्वनिभ्यश्च वो नमो नमः स्वभ्यश्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दने च व्युत्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च विष्टाय च नमो मेढुश्चमयजेशमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय समुद्धने च नमो अग्रियाय च प्रथमाय च नमो अचवे च जराय च नमः शीघ्रियाय च शीभ्याय च नमः ऊर्म्याय च वस्वन्याय च नमः सोदस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च अल्भाय च नमो जघन्याय च बुद्धियाय च नमः सौभ्याय च हर्याय च नमो याम्याय च क्षेम्याय च नमो वर्वर्याय च खल्याय च नमः श्लोक्याय च अवसान्याय च नमो अवन्याय च कक्षाय च नमः सवार्धस्रवाय च नमः आसेनाय च शरधाय च नमः शूराय च भिण्डदे च नमो वर्मणे च रोधने च नमो बिल्मिने च कवचने च नमः सुदासेनाय च नमो दुन्दुभ्याय च रण्याय च नमो दुष्टवे च पुरुषाय च नमो दौताय प्रहिताय नमो शङ्कने च यशोपते च नमस्तेक्ष्णे च वे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः स्तुत्याय च पथ्याय च नमः काट्याय च नैप्याय च नमः सूद्याय च रस्याय च नमो नाद्याय छन्दाय नमः कुप्याय च वट्याय च नमः वर्षाय च नमो मेघ्याय च विद्युत्याय च नमः इन्द्रियाय च तप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तवाय च हरों हर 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 कालहर कष्टहर दुःखहर सर्वदारिद्र्य दुःखहर हरों हर हर नमस्ते रुद्राय नमः कान्ताय च अरुणाय च नमः चण्डाय च विष्णुते च उग्राय च भीमाय च नमो ग्रेवदाय च दूरेवधाय च नमो हन्द्रे जानीशे च नमो वृक्षेभ्यो हर्येशेभ्यो नमस्ताराय नमः शम्भवे च योभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च उदराय च नमः तीर्थ्याय च पूज्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय च उत्तरणाय च नमः तार्याय च लाद्याय च नमः शिष्प्याय च वेण्याय च नमः सिगत्याय च प्रवाक्ष्याय च नमः प्रवत्स्याय च नमः कुंशलाय च क्षेनाय च नमः कवर्धने च बुलस्तये च नमः गोष्ठ्याय च गुष्याय च नमः स्थल्प्याय च गेक्ष्याय च नमः कार्त्याय च खोरेष्ठाय च नमो दय्याय च वेश्प्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्काय च ऋत्याय च नमः औलप्याय च औलप्याय च नमः ऊर्म्याय च सौर्म्याय च नमः पन्याय च पर्णशद्याय च नमो रुमानाय च बिड्ढते च नमः खेदे च प्रखेदे च नमो खिरिकेभ्यो देवानाकृतयेभ्यो नमो क्षीणकेभ्यो नमस्तमे प्रियस्मे धीतिष्टमे कृतिष्टमे सरस्वमे शोकस्टमे श्रावस्तमे चतुष्टमे ज्योतिष्टमे स्वष्टमे प्राणस्वमे व्यानस्वमे सुष्टमे चित्तञ्जमाधीतञ्जमे वाक्चमे मनस्वमे चक्षुष्टमे स्वतञ्जमे दक्षस्टमे वलंसमोजस्वमे सहस्रमे राजस्मे आत्माञ्जमे धनुष्टमे सर्वं समर्पणस्वमे गानस्वमे स्थानस्वमे परोगंस्वमे श्रीराणस्वमे ज्येष्ठञ्जमाधिपत्यञ्जमे मन्यस्वमे भावस्वमे भस्मे जयमाचमे महिमाचमे वरिमाचमे वृष्माचमे द्राभियाचमे वृद्धञ्जमे वृद्धस्वमे सत्यञ्जमे सद्धावनिष्टमे धनञ्जमे क्रीडास्मदिष्टमे जातञ्जमे विश्वाञ्जमे शोक्तञ्जमे सुगूर्धञ्जमे वित्यञ्जमे वेद्यञ्जमे भूतञ्जमे भविष्यञ्जमे सुगञ्जमे सुबधञ्जमार्धञ्जमार्धस्मे वृत्तञ्जमे वृत्तस्मे मादिष्टमे समुदिष्टमे सज्जमे मयस्वमे प्रेञ्जमे न कामस्मे कामस्मे सोमस्मे भद्रञ्जमे श्रेयस्वमे वस्यस्वमे शस्वमे भगस्वमे धरुणिजमे यन्ताचमे दत्ताचमे क्षेमश्चमे रतिस्वमे विश्वञ्जमे महस्वमे संविच्चमे ज्ञातञ्जमे सोष्टमे प्रशोष्टमे शीरञ्जमे लेशमटञ्जमे उटञ्जमे क्षञ्जमे नामयच्चमे दिवादष्टमे दीर्घायत्वञ्जमे नमित्तञ्जमे भयञ्जमे सुगञ्जमे क्षेरञ्जमे सुषाचुनिरञ्जमे भूतमे सुनुदाचमे भयस्वमे रसस्वमे कृतञ्जमे मधुचमे सद्यश्चमे स्वेदिष्टमे कृषिष्टमे वृषस्वमे जैतञ्जोद्भिद्यञ्जमे रयिष्टमे रायिष्टमे पुष्टञ्जमे पुष्टस्वमे विभुचमे प्रभुचमे बृहयश्चमे यवास्वमे मासास्वमे
जला स्वयं उद्गा स्वयं खल्वा स्वयं गौधूमा स्वयं सरा स्वयं प्रियंग स्वयं स्वयं श्यामाका स्वयं निवारा स्वयं अस्मा शिवर्तिका स्वयं गरिया स्वयं रोदा स्वयं जगदा स्वयं स्वयं हिरण्यं स्वयं स्वयं हिरण्यविद्र स्वयं शाम स्वयं लोहं स्वयं जिस्वाप स्वयं विरुद्ध स्वयं स्वयं कृष्णवचन स्वयं कृष्णवचन स्वयं ग्राम्य स्वयं पशवारण्याच यज्ञेन कल्पन्ता विद्यंजमय विद्यस्मय भोजंजमय भोधिस्मय सदिस्मय कर्मस्मय शक्तिश्च मेध्यस्तमय यमस्वदिस्मय गतिस्मय दिस्वेन्द्रस्मय सोमस्वेन्द्रस्मय सवितान्द्रस्मय सरस्वतीन्द्रस्मय पूषान्द्रस्मय बृहस्पतिस्वेन्द्रस्मय मित्रस्वेन्द्रस्मय वरुणस्वेन्द्रस्मय दुष्टास्वेन्द्रस्मय धातास्वेन्द्रस्मय शनोस्वेन्द्रस्मय मरुदस्वेन्द्रस्मय विश्वेश्वमय देवान्द्रस्मय पृथ्वीश्वेन्द्रस्मय इंद्रस्वेन्द्रस्मय ज्योतिस्वेन्द्रस्मय दिहस्वेन्द्रस्मय मूर्धान्द्रस्मय प्रजापतिश्चन्द्रस्मय अगुंसुष्टमय रश्मिष्टमेदाभ्यन्तर्यां स्वेन्द्रवायुष्टमेत्रां सुनाश्वष्टमय प्रतिप्रस्थांस्मय शुक्रष्टमय मन्त्रीष्माग्रं सुदुग्रहाष्टमय दिग्राक्षां स्वयन्द्राज्ञष्टमय वैश्वदेवस्म तदीया स्वयमाहेन्द्रस्मादित्यष्टमय सावित्रस्मय सारसस्मय पौषस्मय पात्मय दस्मय हरियोजनस्मय धस्मय बर्हिस्मय वेदिस्मय दिष्णियास्मय शिष्टमय जास्मय ग्रावाणस्टमय स्वरवस्वप्रवास्मय धीवनेशमय द्रोणकलहस्मय वा दिव्यान्मय भूतोरुष्म आधुनिस्माड्डी धन्जमय हविर्धानजमय गृहास्मय शिरस्मय पुरोडाशास्मय पच्छदास्मय प्रवृद्धस्मय अड्डिष्टमय घर्मस्मय कर्षमय सूर्यस्मय प्राणस्मय स्वमय धुधीष्टमय तिदिष्टमय तिदिष्टमय ज्यौष्टमय चक्रे रंगयोधस्मय यज्ञोदामचमय सापचमय समुष्टमय दीक्षाचमय तपस्तमय वृतश्चमय वृतंजमय हो रात्रियो ऋष्या बृहद्रथंतरेशमय यज्ञेन कल्पेतां गर्भास्मय उत्साहस्मय त्रिवीचमय नित्यवाचमय द्वितीयोशमय पंचावचमय द्रवस्मय द्रयवाचमय द्रयोचमय पष्टवाचमय फष्टोदिच मोक्षाचमय प्राणमय धेनुस्मय यज्ञोदां प्राणो यज्ञोदां व्यानो यज्ञोदां चक्षुर यज्ञ रागुस्त्रोत्रं यज्ञोदां मनो यज्ञोदां वा यज्ञोदामात्मा यज्ञोदां यज्ञो यज्ञोदां एकाचमय तस्मै पंचहे सहस्रे सावृजः सहस्राक्ष सहस्रपाद सभमुषुधा व्रतवाते तिष्ठदिशाङ्गलं पुरुषैवं सर्वं यद्भवते च भुजमुदां तस्यैषानहैदन्ये नाद्रोदे तावान् पादोस्य विश्वाभूतानि त्रिपादस्यं तद्वे त्रिपादोधवते पुरुषः पादोस्य भवात्मनः विश्वविक्रमतो शासनार्थस्मात् बर्हि प्रोक्षिणा पुरुषं जातमकृतादेवायन्दा साध्यास्मात् यज्ञासृतः संभृतमसदाज्यं पुरुषोस्तावशक्रेवा दिव्यानो अरण्यान् ग्राम्यस्मात् यज्ञासृतः एकैच्छोभ्यातः कवयज्ञस्मात् जाता जवयः पुरुषमितभूतधाव्यक्लं शङ्कमस्य बाहुका पुर पादावच्छेदे ब्राह्मणो समगमासीद् बाहुराजन्यकृतः नीलपोषि शुभ्न गणेशेन ब्राह्मणो सिंहमासीद् बाहुराजन्यकृतः औरोधस्य द्वैष्यः अभ्यागं शूद्रो जायत चन्द्रमानु नमः पार्वतीपतये हर हर महादेव हर भोला शंकर भगवान की जय। हे बोलो शारदा चंद्रमौलीश्वर भगवान की जय।